ಸಹಸ್ರನಾಮವನ್ನು ಕಲಿತಾ ಇದ್ದೀವಿ ಈಗಾಗಲೇ ಅರ್ಧಕ್ಕಿಂತ ಹೆಚ್ಚಾಗಿ ಕಲಿತು ಮುಗಿಸಿದ್ದೀವಿ ಈಗ ಮುಂದಕ್ಕೆ ಹೋಗೋಣಂತೆ ನೂರ ಇಪ್ಪತ್ತ ಒಂದನೇ ಶ್ಲೋಕ ಆಷಾಢಶ್ಚ ಆಷಾಢಶ್ಚ ಆಷಾಢಶ್ಚುಷಾಂಡ್ಚ ಧ್ರುವೋಥ ಹರಿಣೋ ಹರಃ ಧ್ರುವೋಥ ಹರಿಣೋ ಹರಹ वपुरा वर्तम्यो वपुरा वर्तम्यो वसुश्रेष्ठो महापतः वसुश्रेष्ठ महापथ आषाढ़ सुषाणश्च ध्रुवोथ हरिणर वपुरा वर्तमने वसुश्रेष्ठो महापथ शिरोहारी विमर्शश्च शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः सर्वलक्षणलक्षितः अक्षश्चरतयोगी च अक्षश्चरतयोगी च सर्वयोगी महाबलः सर्वयोगी महाबलः शिरोहारी विमर्शश्च सर्व लक्षण लक्षीत हा च सर्वयोगी महाबलः महाबल हा समामनायो समामनाया हा समामनायो समामनाया तीत्थ देवो महारता हा अनुष्ठुप ಸ್ತಿ ಅಂತ ಇದೆ ಅವಾಗ ಸಮಾಂನಾಯಃ ಅಂತ ವಿಸರ್ಗ ತಗೊಂಡಾಗ ಸಾಗಿ ತಾ ಮಾತ್ರ ಉಳ್ಕೊಳ್ಳುತ್ತೆ ಆವಾಗ ತೀರ್ಥ ದೇವೋ ಮಹಾರಥಃಃ ಅಂತ ಹೇಳಬೇಕು ಸಿಂಗಲ್ ಲೈನಲ್ಲಿ ಹೇಳೋದಾದರೆ ಸಮಾಂನಾಯ ತೀರ್ಥ ದೇವೋ ಮಹಾರಥಃಃ ಅಂತಲೇ ಹೇಳಬೇಕಾಗತ್ತೆ ನಿರ್ಜೀವೋ ಜೀವನೋ ಮಂತ್ರಃ ನಿರ್ಜೀವೋ ಜೀವನೋ ಮಂತ್ರಃ शुभाक्षो बहु शुभाक्षो बहु कर्कषः समाम्नायो समाम्नायः तीर्थदेवो महारतः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहु रत्नप्रभूतो रत्नाङ्गो रत्नप्रभूतो रत्नाङ्गो महार्णवनिपावनवत् महार्णवनिशानवित् महार्णवनिशानवित् मूलं विशालो ह्यमृतो मूलं विशालो ह्यमृतो व्यक्ता व्यक्तस्तपोनिधिः व्यक्ता व्यक्तस्तपोनिधिः रत्नप्रभूतो रत्नाङ्गो महार्णवनिशानवित् मूलं विशालो ह्यमृतो ವ್ಯಕ್ತಾವ್ಯಕ್ತಸ್ತಪೋ ನಿಧಿ ಆರೋಹಣೋ ಅಧಿರೋಹಶ್ಚ ಅಲ್ಲಿ ಎಸ್ ಅನ್ನುವ ಸಿಂಬಲ್ಲು ಬಿಡಿಸಿದ್ರೆ ಅಧಿರೋಹಶ್ಚ ಅಂತಾಗತ್ತೆ ಸೇರಿಕೊಂಡ್ರೆ ನೋಣ ದೀರ್ಘವಾಗಿ ಎಳೆದು ಹೇಳಬೇಕು ಆರೋಹಣೋಧಿರೋಹಶ್ಚ ಶೀಲಧಾರಿ ಮಹಾಯಶ ಶೀಲಧಾರಿ ಮಹಾಯಶ महाकल्पो सेना कल्पो महाकल्पो योगो युगकरो युगकरो हरी योगुगरो हरी आरोहण दिरोह महायशाह सेना कल्पो महाकल्पो योगो युगको हर युगरूपो महारूपो युगरूपो महारूपो महानागहनोवधः महानागहनोवधः न्यायनिर्निर्वपणःपादः न्यायनिर्वपणःपादः पण्डितो ह्य च पण्डितो ह्य च लोपमः युगरूपो महारूपो महानागहनोवधः न्यायनिर्वपणःपादः पण्डितो ह्यचलोपमः बहुमालो महामालः बहुमालो महामालः शशिहरसुलोचनः शशिहरसुलोचनः विस्तारो लवणः कूपः विस्तारो लवणः कूपः स्त्रियुगः सफलोदयः त्रियुगः सपलोदयः बहुमालो महामालः शशिहरसुलोचनः विस्तारो लवणः कूपः त्रियुगः सपलोदयः त्रिलोचनो विषण्णाङ्गो त्रिलोचनो विषण्णाङ्गो मणिविद्दो जटादरः मणिविद्दो जटादरः बिन्दुर्विसर्गस्सुमुखः बिन्दुर्विसर्गस्सुमुखः शरःसर्वायुधः सहः शरःसर्वायुधः सहः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटादरः बिन्दुर्विसर्गस्सुमुखः शरःसर्वायुधः सहः निवेदनस्सु का जातः निवेदनस्सु का जातः सुगन्धारो महाधनुः सुगन्धारो महादनुः गन्धपाली च भगवान् गन्धपाली च भगवान् उत्तानस्सर्वकर्मणा सर्वकर्मणां निवेदनः सुखा जातः सुगन्धारो महादनुः गन्धपाली च भगवान् सर्वकर्मणां मन्थानो बहुलो वायुः मन्थानो बहुलो वायुः सकलस्सर्वलोचनः सकलस्सर्वलोचनः तलस्तालः करस्थाली तलस्तालः करस्थाली ऊर्ध्वसं संहननो महान् ऊर्ध्वसंहननो महान् मन्थानो बहुलो वायुः सकलस्सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहननो महान्